पश्यामि शृणोमि इति अनुभवयोः तदभानप्रसङ्गः चक्षुः श्रोत्रयोः अयोग्यत्वात् इति वाच्यम्। चक्षुः श्रोत्ररूपकरणविशेषप्रयोज्य जातिविशेषयोः तत्प्रवृत्तिनिमित्तत्वेन उक्तानुभवविषयत्वोपपत्तेः। कथं तर्हि पश्यत्यचक्षुः सशृणोत्यकरणः इति प्रयोगः। तत्र अचक्षुः अकर्ण इति विशेषण समभिव्याहारान् अनुपपत्या पश्यति शृणोति इति चाक्षुषश्रावण साक्षात्कार योग्य। भवतां ध्वनिः न सम्यक् श्रूयते स्वामिचरणः। मन्त्रस्य अर्थः किं वर्तते? अपाणिपादो यवनो ग्रही। सम्यक् न श्रूयते स्वामिचरणः। इदानीं किञ्चित् सम्यक् आयाति स्वामिचरणः। अच्छा, तो कथं तर्हि अत्र पूर्वपक्षः पश्यत्यचक्षुषशृणोत्यकरणः इत्यस्य प्रयोग इति श्रुतिवाक्यं कथं सुसङ्गतम्? तत्र अचक्षुः अकर्ण इति विशेषण समभिव्याहारानुपपत्या पश्यति शृणोति श्रोत्योः चाक्षुषश्रवण साक्षात्कार विषयत्वयोग्य सर्वार्थ गोचर साक्षात्कार विषयिणी लक्षणा कल्प्यते। नो चेत् तत्र अंधबधिरादीनाम् अपि श्रवण दर्शनादौ अधिव्याप्तिः स्यात्। ईश्वरे वा तत्र वैकल्यम् अंधत्वबधिरत्वादि प्रसंगः स्यात्। तो तत्र सर्वगोचर साक्षात्कार विषयिणी लक्षणा अत्र कल्प्यते। दर्शनादि शब्दो रूपालोकनादि लोकनादिवाचकः इत्यङ्गीकारोऽपि इह इति अंगीकारोऽपि ही रूपालोकन विषयत्व योग्य रूप तदाश्रयादि रूप सर्वार्थ गोचर साक्षात्कार विषयिणी लक्षणा कल्पनीया। नो चेत् अपाणिपादो जवनो गृहीतः तत्र ईश्वरे पाणिपादादिरहितत्वं स्यात्। पाणिपादादि सर्वतः पाणिपादं पाणिपादः पाणिपादं तत्सर्वतोक्षिशिरो मुखः इत्यादि वचोभिः विरोधः भविष्यति। तो अचक्षुष्टत्व और बधिरत्वादि हेतुकेन तत्र श्रवण दर्शनादि वैकल्यं नास्ति, किन्तु विशेषण समभिहार तत्र विशेषण साक्षात्कार विषयिणी तस्य सर्वार्थ गोचर साक्षात्कार विषयिणी लक्षणा उच्यते। लक्षणा ईश्वरे कल्प्यते। अत्र अन्यथा पश्यत्य चक्षुरित्यस्य चक्षुरभावेऽपि रूपं साक्षात्कार करोति इति अर्थलाभे सति विशिष्य रूपग्रहण सामर्थ्येन तदाश्रयादि साक्षात्कार भाव प्रतीति प्रसंगात्। यदि लक्षणा न कल्प्यते तो तर्हि रूपग्रहण सामर्थ्ये सति अपि तदाश्रय साक्षात्काराभाव प्रतीति प्रसंगात्। अग्रिम पठ्यताम्। तत्र चक्षुः अकर्ण इति विशेषण संभवतः केवलं पठ्यत एव, अस्य विचारः अस्माभिः यः कृतं तावत्। तत्र अचक्षुः अकर्ण इति विशेषण समभिव्याहारानुपपत्या पश्यति शृणोति इति चाक्षुषश्रावण साक्षात्कार विषयत्व योग्य सर्वथा अगोचर साक्षात्कार विषयिणी लक्षणा कल्प्यते। दर्शनादि शब्दो रूपालोकनादिवाचक इति अंगीकारेऽपि ही रूपालोकन विषयत्व योग्य रूप तदाश्रयादि रूप सर्वार्थ गोचर साक्षात्कार विषयिणी लक्षणा कल्पनीया। अन्यथा पश्यत्य चक्षुः इत्यस्य चक्षुराभावेऽपि रूपं साक्षात्करोति इति अर्थलाभे सति
विशिष्य रूपग्रहण सामर्थ्येन तदाश्रयादि साक्षात्कार भाव प्रतीति प्रसंगात् न च इह तथा दृष्टा श्रोता इत्यादिषु दृशि धात्वादीनां लक्षणा कल्पनीया येषां परमेश्वरान्य विषयत्वेन मुख्यार्थ परिग्रहापत्तेः अतः परमेश्वराद् अन्यो अयम् अंतर्यामी इति सूत्रं व्याकुर्वन् सिद्धान्तयति अधिदैवाधिलोकादिषु अंतर्यामी पृथिव्यादि अंतर्यामी पृथिव्यादि इति त्रं व्याकुर्वन् सिद्धान्तयति यत्किञ्चित् उपरि यत्र आगम्यते पृथिव्यादि अन्तर्यामितया श्रूयमाणः परमेश्वर एव स सर्वान्तरत्वादि तद्धर्मव्यपदेशात् अग्रे पठ्यते। जी अधिदैवाधिलोकादिषु अधिदैवादिषु अन्तर्यामि इत्यस्य व्याख्यानं जी पृथिव्याद्यन्त अंतर्यामी इति अंतर्यामित्रा ब्राह्मणे पृथिव्यादिस्तन इत्नवन्तम् अधिदैवं यः सर्वेषु लोकेषु इत्यधिलोकं यः सर्वेषु वेदेषु इति अधिवेदं यः सर्वेषु यज्ञेषु इति अधियज्ञं यः सर्वेषु भूतेषु इति अधिभूतं प्राणवाक् चक्षुः श्रोत्राद्यात्मान आत्माद्यात्मान्तत्वस्य परमेश्वरधर्मत्वं क्व प्रसिद्धम् इत्याकाङ्क्षायां माह अथर्वशिरसि इति अमृत शब्द अमृत शब्द शब्दो अ, अम शब्दोक्तम अनादिम उक्तम उक्तवत्वं सर्वांतर सर्वांतरत्वाद इत्यादि शब्दग्राह्यम् इति दर्शयति स त आत्मा इति विश्वाधिकस्य हेय प्रपंचानुप्रवेशो विरुद्ध इत्याशंक्य विश्वाधिकत्ववद एव विश्वरूपत्वम् अपि श्रुति प्राप्तम् अंगीकरणीयम् इत्याह यथा विश्वाधिक इति विरोध परिहारस्त्वम् अमृत शब्देनैव विकार दोषास्पर्शपरेण सूचित इत्याह तद्विकारे इति प्रतिपर्यायमिति तत्तद अनुप्रवेश प्रयुक्त तत्तद्दोष संस्पर्श शंका परिहारार्थमेव यत्नेन प्रतिपर्याय अमृत शब्द प्रयोगः कृतः कृतः इत्यर्थः अमृत अमृतपाठे अग्रे पठामि स्वामिचरणः स्पष्टं प्रतिपर्यायम् अमृतशब्दः तत्र प्रयुक्तम् इदानीम् आगतः स्वामीजी जी अथर्वशिरस्यापि प्रतिपर्यायम् अथर्वशिरस्यापि सोऽन्तराद् अन्तरं प्रविशति इति सर्वान् अनुप्रवेशम् अभिधाय यो वै रुद्रः स भगवान् इत्यादि विबुध कृतपरमेश्वरस्तुतिमुखेन सर्वानुप्रवेशप्रयुक्त सार्वात्म्यप्रपञ्चेन ब्रह्म विष्णवादि पर्यायेषु सर्वेष्वपि तत्तद् अनुप्रवेशप्रयुक्त तत्तद्दोष संस्पर्श शंका परिहारार्थमेव प्रतिपर्यायम् ऐश्वर्यादि षाड्गुण्य सामग्र्य प्रतिपादको भगवच्छब्द इत्याह अथर्वशिरसि च इति षाड्गुण्यं तत्र ऐश्वर्यादीनि भवन्ति जी षाड्गुण्यम् ऐश्वर्यादीनि भवन्ति जी अग्रे पठामि ज्ञानं वैराग्यम् ऐश्वर्यं श्रियः यदि सत् षाड्गुण्यम् राम भगवती
भगीरथीरिणा तदुपादकम् ऐश्वर्यम् अथर्वशिरसि भगवत् शब्देन उक्तम्। ये भगवत की मतवर्तीय भविष्यति भगवत तत्र प्रणः क्या नेट् मध्ये इति किञ्चित् वैकल्यं भगवान् विभाति। तथा च शरीराभावे स्वसिद्धैश्वर्यवशात् तत्तिनिव न आयाति स्वामीचरणः, मध्ये मध्ये वैकल्यं भवति। तेन स्वामी बहुधा युतावत् पठ्यते। एवं च तन्नियमन शक्तिविशेषोपधानेन शरीरविशेषोपधानेन वा तत्र तत्र परमेश्वरस्य स्थितिरपि उपपद्यते। दिशा जी। अदृष्टो दृष्टाख्यादिकं तु इत्थं व्याख्येयम्। इत्थं व्याख्येयं अदृष्टो श्रवणापि बहुभिः यो न लभ्यः श्रुतवन्तोऽपि बहवो यं न विद्युः। अनुशिष्टः ये श्रुत्यन्तरम् अन्यत्र स्मात् श्रुतिः आनीय अत्र अन्तर्यां ब्राह्मणे तु नास्ति, किन्तु कषश्रुतिः अत्र उपन्यस्ता अस्यैव श्रवणायापि बहुभिर्यो न लभ्यः अदृष्टो दृष्टा इत्येतीत्यादि इत्थं व्याख्येय। एवं च तत्तत् नियमनशक्तिविशेषोपधानेन शरीरविशेषोपधानेन वा तत्र तत्र परमेश्वरस्य स्थितिः अपि उपपद्यते। और अदृष्टो दृष्टः ये यह पृथिव्याम अंदर ये संचरण यह पृथ्वी वेद इत्यादि अदृष्टः स्वयं अदृष्टा यह दृष्टः इत्यादिकं तु श्रवणायापि बहुभिर्यो न लक्ष्यः श्रुतवन्तोऽपि बहवोऽयं न विद्युः आश्चर्यो वक्ता इति इत्यादि रीत्या अदृष्टो दृष्टा इत्यस्य व्याख्यानं स्यात्। जी। श्रवण मनन साक्षात्कार श्रवणं मनन विज्ञान साक्षात्कार विषयो भवति। मंदान दर्शनात् मंदान शुक्यन्तर दर्शनात् काशरश्रुति अत्र उदाहृता अस्मिन् मंदानां श्रवण मनन विज्ञान साक्षात्कार अविषयो भवति अतएव अदृष्टा। वस्तुतस्तु अदृष्टानां स्वयं अदृष्टा, किन्तु अदृष्टः स्वयं अदृष्टा सन् केनापि न उपलक्ष्यते अन्यत् सर्वं पश्यति। तत्र कूटस्थ तटस्थ इत्यादि रीत्या अस्य व्याख्यानं भाष्यकारे उतो तस्मै तन्वं विसस्रे यायैव प्रत्यौषधि सुवासाः। उतो तस्मै मन्दानां न अतीव पदवाक्यादिषु निष्णातानां कृते शब्दार्थयोः सम्यक् ज्ञानं भवति रहस्यं तेषां कृते आविष्क्रियते। ये मन्दाः सन्ति उतत्वः पश्यन् आया किरीटाय अत्र विच्छिद्य विच्छिद्य आयाति। अच्छा अच्छा आश्चर्यो वक्ता कुशलो न शिष्टा।
इदानीं श्रूयते इदानीं मम ध्वनिः तत्र प्राप्नोति किम् सम्यक् आयाति स्वामी शरणम्। शोनु भवता पठ्यते अतः अग्रे आश्चर्यो पठामि स्वामी शरणः। आश्चर्यो वक्ता कुशलोस्य लब्धा आश्चर्यो ज्ञाता कुशलो निशिष्टः इति श्रुत्यन्तरदर्शनात् अन्धानां श्रवणं मननविज्ञान साक्षात्कारी विषयो भवति। ये धीराः श्रोत्री मंत्री विज्ञात्री द्रष्टारः तच्छरीरकः तन्यन्तापि भवति। अतः अन्यः कश्चन श्रवणादिकर्तृशरीरकः स्वतन्त्रस्तन्यन्ता नास्ति इति तत्संकल्पोपज्ञैव तद्विषयश्रवणात् श्रवणादिसिद्धिः इति यद्वा दर्शनादिशब्दाः चाक्षुषादिज्ञानपराः अदृष्टादिशब्दाः बहुव्रीहि समासाः। ततश्च स्वयं चक्षुरादिकरणकज्ञानविषयीकृतार्थरहितः चक्षुराद्यभावेन तत्करणकज्ञानरहितत्वात् अथापि दृष्टा श्रोता मंता विज्ञाता च चाक्षुषादिज्ञानगोचरत्वार्ह सकलनियमनोपयोग्य शेषविशेषगोचर स्वतः शुद्ध साक्षात्कारवान् अन्यः तथा भूत साक्षात्कारवान् अस्ति इति यद्वा अदृष्टादिशब्दाः तत्पुरुषाः स्वनियम्य देव मनुष्य पशु पक्षी सरीसृपादि दर्शन श्रवण मनन बुद्ध्य विषय एव सन् स्वयं दर्शनादिमान् भवति। स्वनियम्यैः नियम्यैः तैः ये बहिरिन्द्रियैः दृश्यन्ते द्रष्टुम् अशक्या ये शब्देन ज्ञायन्ते तद्गोचर शब्दस्यापि प्रवृत्त्या ये बुद्ध्या परं निश्चीयन्ते तथा निश्चेतुम् अपि अशक्याः ये मनः कृत्य संशयमात्रगोचराः भवन्ति सर्वानपि स्वातन्त्र्येण नियमनार्थं साक्षात्करोति एवं भूतः अन्यः कश्चित् दर्शनादिमान् अस्ति इति। ननु सर्वत्रापि अस्मिन् व्याख्याने केनचिद् अवच्छेदेन द्रष्टान्तरादिनिषेधो वैवक्षिको न मुख्यः। स च अंतर्यामिनो जीवत्वाभ्युपगमेन दृष्टादिशब्दानां चाक्षुषज्ञानादिमत् परत्वाभ्युपगमेन चक्षुष्यत्वनिर्वाहे संभवति न युक्त इति चेत् उच्यते। असंकुचित सर्वप्रपंच नियंत्रित्वम् अमृतशब्दोक्तम् अनादिमुक्तम् अमृतश्रुतिः इत्येतत् सर्वं परमेश्वरात् अन्यत्र न संभवति इति तद्वशाद् अंतर्यामी परमेश्वर इति सिद्धौ अयं नान्योस्ति नान्योतो अस्ति इत्यादि वाक्यशेषः अत्रैव संगमयितव्यः। तत्संगतिः सर्वानियंत्रित्व विशिष्ट दृष्टांतर निषेधादि परत्व कल्पना एव लभ्यते। किंच अयं वाक्यशेषः प्रकृतस्यन्तर्यामिणः तुल्यर्थतया तदुत्कर्ष पर्यवसायी व्याख्येयः। न च अंतर्यामी जीव इति अंगीकृत्यास्य वाक्यशेषस्य जीवाद् अन्यः चक्षुरादिकरणाधीन ज्ञानो न अस्ति इत्यर्थकल्पने कश्चित् उत्कर्षो
वर्णितः पर्यवस्यति। तेन ततः अन्यस्य परमेश्वरस्य स्वतः सिद्ध सर्वविषयज्ञानसिद्ध्या तदपकर्षस्यैव पर्यवसानात्। तस्मात् प्रस्तुत सकल प्रपंच नियंत्रित्व विशिष्ट दृष्टान्तर निषेधादिपरतैव व्याख्यानम् उचितम्। अष्टपुनि तस् व्याख्यानम् उचितम्। तस्य समाभ्यधिकाराहित्यरूपोत्कर्षपर्यवसायित्वात्। अपि च नान्यतो अस्ति इति अनन्यशब्दव्युत्पत्त्यनुसारादपि प्रदर्शित व्याख्यानौचित्यम् अनुसन्धेयम्। अन्येतरादिशब्दानां हि प्रतियोगिकदृशे तद्भिन्ने व्युत्पत्तिः, न तु तद्भिन्नमात्रे। अतएव खलु इषु नामके कृतौ विस्तृतिं प्रकृतिं विधाय श्रुतेः समानम् इतरतश्येनेन इति वाक्यम् इतरशब्दस्य प्रस्तुत विदृष्टिति विकार रूप वैशेषिक प्रस्तुत विष्टुति प्रस्तुत विष्टुति विकार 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 विष्टुतिम प्रकृतिम विकार रूप वैशेषिका विधाय अत्र विकसित भाजे। अतएव खलु ईशु नामधेय कृतौ यज्ञेन ये कृतौ विष्णुतिं प्रकृतिं विधाय श्रुते समानमितरच्छेनेन इत्यादि इति वाक्य इतर शब्दस्य प्रस्तुत विष्णुति विष्णुति विकार रूप वैशेषिकांग सदृशपरत्वात् तद्वाक्यं सदृशानां शेन वैशेषिकांगानां लौहितोष्णीतत्वा उष्णीषत्वादिनाम् अतिरेशकम्। तथा क्षीणया लोहितोष्णीषारित्विजाः भवन्ति, एवमेव इहापि लोहितोष्णीषारित्विजा इत्यादिवत् प्रकृतादिषु आकाररूपादिषु वैशेषिकांगात् इतरस्य लोहितोष्णीषत्वादेः क्षीणवैशेषिकांगस्य निरपेक्षकः एवमेव इहापि न तु तदन्नमत्रे ईषु नाम कृते यज्ञस्य कश्चित् उदाहरणं दीयते। कस्मिन् विषये उदाहरणं दीयते? नान्यो तो अस्ति इति अनन्यशब्दव्युत्पत्त्यनुसारादपि तत्र नान्यो अतः नान्यः अस्ति तत्र अनन्यशब्दव्युत्पत्त्यनुसारादपि नोन्धनीः तत्र श्रुते सम्यक् सर्वेभ्यः श्रूयते स्वामिचरणः, किन्तु पुनः विच्छिद्य आयाति स्वामिचरणः। तत्र वैकल्यम् अस्ति नेट् मध्ये प्रपीयते। क्योंकि जगन्नाथ ऋषिराव ओहो समाप्त अस्मिन् वाक्ये सदृशानां शेन वैशेषिकांगानां लोहितौष्णीषत्वादीनाम् अतिदेशकम्। न तु श्येने इषौ च साम्येन चोदकप्राप्तानां वैकृताङ्गानाम् अनुवादकम् इति पूर्वतन्त्रे वचनाति। वचन अत्युत्कृष्टविचारेण यद्यपि वार्तिककारपक्षे विष्णुति प्राकृताङ्गादिषु विष्णुतिं करोति इति अत्र उद्देश्यत्वेन प्रकृतादिपरस्य चोदकसन्निहितस्य प्राकृताङ्गजातस्य अनुवादकः इतरशब्दो न तु तत्र विधेयत्वेन प्रकृतादिषु आकाररूपादिषु वैशेषिकाङ्गाद् इतरस्य
लौहितोष्णैषत्वादेः शेन वैशेषिकाङ्गस्य निर्देशकः। नित्यं चलति प्रकरणं न नान्योतोऽस्ति दृष्टा नान्योतोऽस्ति मंता इत्यादि शब्देषु अतर अन्यः येषाम् अनन्यत्वं कपि न अभिवर्तते इत्यत्र मीमांसा। येन सादृश्यविधानेन द्वैतपदार्थानुप्रविष्टतया तत्पक्षे शेन गतः स्वतन्त्रः। अग्रे पठ्यताम्। शेन पक्षे स्वतन्त्रः। अग्रे पठ्यताम्। आगता ध्वनि आगता न वा? जी इदानीं श्रूयते सम्यक्। अग्रे भवता पठ्यते। जी नान्योतोऽस्ति दृष्टा नान्योतोऽस्ति मन्ता इति नान्यत्वम् अनन्यत्वं कस्मिन् पक्षे वर्तते तत्र विष्णुति दृष्टान्ते अपरश्येन यागे वैशेषिकाङ्गत्वेन लोहितोष्णिसारित्विजा इत्यादि अतिदेश तत्र अतिदेशप्रसङ्गात् इहापि नान्योतोऽस्ति अत्र अन्य सद्वितीयत्वव्यावर्तनाय यद्वा तद्व्यतिरिक्त दृष्टृत्व अन्येषां दृष्टृत्वादीनां व्यावर्तनाय नान्योतोऽपि दृष्टा इत्यादिकम्। न तु शेने ईशौ च साम्येन चोदकप्राप्तानां वैकृताङ्गानाम् अनुवादकम् इति पूर्वतन्त्रे वचनातिदेशविचारे सिद्धान्तितम्। यद्यपि वार्तिककारपक्षे विस्तृतिरूप अप्राकृताङ्गादिषु विस्तृतिं करोति इत्यत्र उद्देश्यत्वेन प्रकृतादि इतरस्य चोदकसन्निहितस्य प्रकृताङ्गजातस्य अनुवादक इतरशब्दो न तु तत्र विधेयत्वेन प्रकृतादिषु अकाररूपादिषु वैशेषिकाङ्गात् इतरस्य लौहितोष्णित्वादेः शेन वैशेषिकाङ्गस्य निर्देशकः। ईशौ लोहितोष्णित्वादि प्राप्तिस्तु विष्टेतुः अन्यस्य ऋत्विगादेः प्राकृताङ्गजातस्य शेन सादृश्यविधानेन तु इतरपदार्थानुप्रविष्टतया तत्पक्षे शेन गतः स्वतन्त्रः। वैशेषिकाङ्गानां कण्टकवितोदनादीनां त्विषौ न प्राप्तिः इष्यते। तथापि प्राकृतविस्तृतिसादृश्यं प्राकृतस्य ऋत्विगादेः अस्ति इति तत्पक्षेपि नेतरशब्दस्य सादृश्यार्थकत्वहानिः। अत एव वार्तिककारैरपि सृष्टिकृतो भक्षप्रतिषेधः स्यात् इति दशमाधिकरणे गृहमेधीय अष्टौ आज्यभागौ ये बहुधा ये संपूर्ण इहापि इदानीं न स्फुरति। ये दाशमिकाधिकरणे गृहमेधीय अष्टौ आज्यभागौ यजति इत्येतत् लक्षणया तदितरपरिसङ्ख्यार्थम् इति गृहमेधीयाधिकरण पंचमपक्षे तदवाक्यम् सदृश यागान्तरमात्रपरिसङ्ख्यापकम् इति अङ्गीकृत्य तत्र अग्निं सृष्टकृतं यजति इति वाक्यस्य सृष्टकृतः सदृशः शेषकार्यान्तरे परिसङ्ख्यार्थत्वं व्यवस्थापितम्। यस्माद् दृष्टो दृष्ट इत्यादि वाक्यशेषान् आञ्जस्याभावाद् अन्तर्यामी परमेश्वर इति अथ उत्तरसूत्रं प्रधानादिपूर्वपक्षत्रय निराकरणार्थत्वेन अवतारयति यदुक्तम् इति। प्रधानादि पूर्वपक्षत्रयः अत्र यद्यपि जीवपक्षः और पुरुष किं विराट पुरुष पक्षः व्यवर्तितं तथापि प्रधानादि पूर्वपक्षत्रय निराकरणार्थम् अवतारयति यदुक्तम्। द्वितीयं सूत्रं किं न च स्मार्तं न च स्मार्तम् अतद्धर्माभिलाषात् शारीरम् न च स्मार्तम् अतद्धर्माभिलाषात् शारीरम्।
सर्वाणि भूतानि योऽन्तरो यमयति इत्यादि अचास्य केवलम् एकवारं भाष्यं पठ्यताम् न च स्मार्तं प्रधानमन्तर्यामी इति श्रुतम् तस्य विकारजडत्वादि धर्म तस्य विकार जड़त्वादि धर्मान अभिलापात अनभिला शारीरो जी धर्म धर्म अनभिलापात् अनभिलापात विकारित्व जडत्वादि धर्माणां तत्र बाधः न कृतं न निराकृताः अत एव स्मार्तं प्रधानम् अन्तर्यामी नास्ति इति अनेन सूत्रेण सूच्यते न शारीरो विराट पुरुषश्च तस्य सकल नियामकत्वाद्य नियामकत्वादि अनुपपत्तिः विराट पुरुषः स्वयं न नियम्यः नियामकः एक सूत्रं वर्तते चूड़ामणौ न नियंता नियामकः न भवति स्वयं कर्तृत्वं स्वयं तत्र कार्यत्वं न भवति अतो विराट इति स्वयं नियम्यः स्वयं स्वात्मानं नियमयितुं न शक्नोति अतएव विराट पुरुषः अपि नास्ति कथं नास्ति तत्र नियामक तत्र पुरुष जीवानाम् इति सिद्धं न च नहीं अंतर्यामिणम् इत्यादिना जीवाद न ये तो अग्रे आगता हुए स्मार्तम विकार जड़त्व धर्माणाम् अनभिलापात् शारीरो विराट पुरुषः न भवति सकल नियामकत्वादि अनुपपत्तेः विराट पुरुषस्य सकल नियामकत्वादि अनुपपत्तेः जीवस्य न भवति उभयोपि भेदेन एनम् अधीयते तो जीवः अपि न भवति जीवस्य तत्र ये अंतर्यामित्वे बह्व्यः युक्तयः दीयन्ते यस्य बहुशास्त्रार्थः प्रवृत्तं तेन जीवस्य सर्वान्तर्यामित्वात् सर्वव्यापकत्वादि सर्व किमासीत् धारकत्वादि अभावात् धारकत्वादीनां अभावात् जीवस्य अंतर्यामित्वं न भवति इति तावता साधितम् तो न जीवः न भवति एतावता हिरण्यगर्भस्य विराट पुरुषस्य और विराट पुरुषस्य और महत्तत्वस्य अंतर्यामित्वं निवारितं तदनन्तरं जीवस्यापि न भवति जीवस्य अंतर्यामित्व निवारणे एतावता शास्त्रार्थे तु निश्चितं किन्तु तथापि तस्य किं स्थूणानि खननन्यायेन उभयेपि भेदेन एनम् अधीयते उभये काणवमध्यन्यशाखिनश्च यो विज्ञाने तिष्ठन् य आत्मनि तिष्ठन् इत्यादिना जीवाद अंतर्यामिणं भेदेन अधीयते ततः परमेश्वरस्य एव सकलान्तर्यामित्वं न तु प्रधान विराट पुरुष जीवानाम् इति सिद्धम् अयमाशयः इतार्पठ्यतां शिवार्गमणिदीपिका सर्वाणि भूतानि योऽन्तरो यमयति इत्यादि आरभ्य अंतर्यामिणो ये धर्मा सर्वश्रुतनियन्त्रित्वादय सर्वभूतनियन्त्रित्वादयः श्रुताः इताग्रे पठ्यताम् ध्वनि नायाति किम् आयाति सम्यक् आयाति शृण्वन्ति स्म आयाति नारायण नारायण धर्माः सर्वभूतनियन्त्रित्वादयः श्रुताः ते सर्वे न प्रधानधर्माः कस्यचित् प्रधाने योजनीय कथञ्चित् प्रधाने योजनीय तत्र यद्यपि विकारित्व जडत्व परिणामित्वादि धर्माणाम् अनभिलापात् एतेषां धर्माणाम् अभिलापः बाधः न क्रियते क्वापि शास्त्रे अत एव एतेषाम् अस्य प्रधानस्य अंतर्यामित्वं कथमपि न सिद्ध्यति तथा हि भूतशब्दः कार्यपरः इति सर्वस्य कार्यस्य कारणाधीनत्वात् सर्वभूतनियन्त्रित्वं यः पृथिव्यां तिष्ठन्नित्यादिकं कार्यवर्गे कार्यस्य कारणाधीनत्वात् सर्वभूतनियन्त्रित्वं भूतशब्दः कार्यपरः इति सर्वस्य कार्यस्य कारणाधीनत्वात् ये भूतशब्दस्य व्याख्यायां महद्विवादः वर्तते तस्य
विद्यावान्य महाभागानां कर्पात्रस्वामिनां शास्त्रार्थे भूत इति शब्दस्य व्याख्यान विषये कश्चित् विवादः वर्तते। जी सर। भूत शब्दस्य कः अर्थः तत्र कार्यपरः अर्थः इत्येव ये शिवार्कमणिदीपिकाकारेण भूतशब्दस्य कार्य एव अर्थः स्वीकृतः। भूतशब्दः कार्यपरः न हि कारणं कार्याधीनम् इति भूतशब्दस्यैव। तो भूतानां सर्वान्तर्यामी अंतर्यामी इति पक्षे अंतर्यामिणः सर्वभूतान्तरात्मत्वम् इति मीमांसते इति प्रोक्तम्। और शिवम मुनि जी जी स्वामी चरण। एकवारं ततः लॉगिन क्रियताम्। ये तो यत्र स्क्रीन एव प्रमष्टा ध्वनि तत् सम्यक् प्राप्नोति। जी ध्वनि सम्यक् अत्र न दृश्यते किमपि। एकवारं सम्यक् अस्ति स्वामी चरण। अच्छा चलो चित्रादिकं न भवति। नैव चित्रमपि दृश्यते स्वामी चरण, सम्यक् दृश्यते। न च स्मार्तम् अतद्धर्माभिलाषात् शारीरश्च। स्मार्तं नास्ति शारीरः, शरीरमस्येति शारीरः जीवः। अतद्धर्माभिलापात् अभिलापात् स्मार्तम् अतद्धर्माभिलापात् न च स्मार्तं प्रधानम् अन्तर्यामी। स्मार्तं यदि श्रुतिषु स्मार्तं प्रधानं न भवति, भवति वा? प्रकृतिः स्मार्तम् एव मन्यते। अतद्धर्माभिलापात् और शारीरश्च जीवः अपि न भवति। यद्वा स्मार्तं प्रधानम् अंतर्यामी न भवति विकारजडत्वादि धर्मानभिलापात् अनभिलापात् और किं नाम विराट पुरुषः अपि न भवति नियम्यस्य नियामकत्वाभावात् और तृतीयः जीवः न भवति। जीवस्य अंतर्यामित्व विषये अनुपपत्तिः तत्र अनुपपत्त्यर्थम् उभयेपि हि भेदेनैनम् अधीयते। एनम् अधीयते तत्र स्मार्तमतं निराकृत्य इदानीं काणवमाध्यन्दनशाखिनश्च यो विज्ञाने तिष्ठन् यः विज्ञानं यमयति या आत्मनि तिष्ठन् या आत्मानं यमयति इत्यादिना जीवाद् अंतर्यामिनं भेदेनैन अधीयते। अतः परमेश्वरस्यैव सकला अंतर्यामित्वं न प्रधान विराट पुरुष जीवानाम् इति सिद्धम्। एतावता अंतर्याम्यधिकारः। अस्य शिवार्कमणिदीपिका श्वः विचारयिष्यामः। भाष्यं तु स्पष्टं जातम्। स्मार्तम् अतद्धर्माभिलापात् अच्छा जी क्या ये चिदुदरे दृढां दशां शिव अस्मिन् ये मौध्वरी तत्र प्राप्नोति सर्वेभ्यः श्रोतुं शक्यते। जी स्वामीपद, जी स्वामीपद। अच्छा ओ बॉबी भट्ट जी। जी स्वामी जी प्रणम्यन्ते सा। नारायण भोग्य भोक्तृमयदा विमर्शगा भोग्य भोक्तृमयका विमर्शगा देवी मां चिदुदरे दृढां दशां देवी मां चिदुदरे दृणां दशाम् आरपयदनल सोममिश्रणः आर्पयद्दनल सोममिश्रण त्वद्विमर्श इह भानुजृम्भणः त्वद्विमर्श इह भानुजृम्भणः। ये भगवती माम अर्थात यह स्तोता कवि भक्तम चिदुदरे दृढ़ाम दशाम प्रापयति आर्पयति। चिदुदरे चैतन्य
रूपगर्भे मां भोक्तृभोग्य विभागापन्नम भोक्तृभोग्य विभाग वर्ज्यम विमर्श विमर्श बलेन भोक्तृभोग्य विभागम प्रविलाप्य चिदुदरे स्वसंविदाकारे उदरे आधारे मां स्थापय। तो तत्र किं भवति सो अनल सोम मिश्रणस्त्वद्विमर्श अर्थक्रमः बलीयान् भवति इति न्यायेन अनल भानु सोम मिश्रणः येषां मिश्रणः त्वद् भानो सोम अनल अग्निकुण्डली कुण्डलिनी सूर्यकुण्डलिनी सोमकुण्डलिनी रूपेण विमर्शात्मिका तव विमर्शात्मिकायाः तव त्वम् उज्जृम्भस त्वं विमर्शात्मिका सती उज्जृम्भस। तो तद निरुपादान संभारमभित्तावैव तन्वते जगदचित्रं नमस्तस्मै कलाश्लाघ्याय शूलिनि। निरुपादान संभार निरुपादानं किं यथा योगिनः स्वसंकल्पेनैव योगिभिः स्वसंकल्पेनैव संकल्पो हि नाम सम्यक् कल्पनम्। तो संकल्पेनैव योगिनां यत् कायव्यूहादिनिर्माणं भवति एवमेव परमेश्वरस्य सत्यसंकल्पस्य अप्रतिहतसंकल्पस्य परमेश्वरस्य संकल्पभूता एव सृष्टि। निरुपादान संभारम अभित्तावैव तन्वते तत्र भित्तिं विना एव यथा पुरा प्रतिबिम्बं विना प्रतिबिम्बस्य शास्त्रार्थः तस्य विचारः कृतम् एवं अभित्तौ भित्तिरहित चित्राणां भित्ति आधारं विना एव निरुपादान संभार भित्तौ तन्वते। कथं तन्वते संस्पन्दात् तत्र संवित स्फुरत्तारूपेण संवित शक्तेः स्फुरत्तारूपेण अभित्तावैव तन्वते। एतत् अलात् चक्रस्य दृष्टान्ते यो वर्तते यतः अलात् चक्राणि तत् ऋजुवक्रा कुटिलादीनि आकृतयः अलात् चक्रात् निर्गच्छन्ति पुनः अलात् चक्रे आगच्छन्ति प्रविलीयन्ते। एवमेव स कलाश्लाघ्यः शूलं यस्य कला अतीव श्लाघ्या स जगच्चित्रं भित्तिं विना एव निर्मातुं शक्नोति। तो शक्तिपक्षे स्वस्मिन् स्वात्मस्ववित्तौ कलय और शिव पक्षे निरुपादान संसार संभारम अभित्तावैव कल्पते। सामग्री संभार संग्रहार्थम कोऽपि प्रयासः तत्र न भवति परमेश्वरस्य भगवत्या वा। इदानीं दृष्टिसृष्टिवादः दृष्टिसृष्टिवाद पक्षे मौध्वनि आयाति क्यों जी पंडित? तो सृष्टि दृष्टिरेव सृष्टि अद्वैत प्रक्रियासु अन्यतमा मन्यते दृष्टिसृष्टिवादः। दृष्टिसृष्टिवादः तत्र सृष्टिरेव दृष्टि यत्किमपि द्रष्टुं परमेश्वरस्य हृदये यत्किमपि द्रष्टुम् इच्छति तदैव सृष्टं भवति। सृष्टिरेव दृष्टिः इति वादं विनेयजनबुद्धिविनयनाय यतीव उत्तमाधिकारिणां कृते एवं अस्याः प्रक्रियायाः उपदेशः क्रियते। मन्नवध्यानां कृते अवच्छेदवादः आभासवादः प्रतिबिम्बवादः तदनन्तरं भवति सृष्टिदृष्टिवादः तदनन्तरं दृष्टिसृष्टिवादः और सर्व अन्यतमः भवति अजातवादः। एवं षट् प्रक्रिया वेदांत प्रक्रियासु दृष्टिसृष्टिवादः एव अन्यतमः मन्यते। प्रस्फुरयन् विनेयजन बुद्धि विनयनाय प्रस्फुरयन् पूर्वं लयात् सृष्टि विकास क्रमः उक्तः। लयात् सृष्टि विकास क्रमः आदौ प्रलये सृष्टि यत्र न भवति या वृत्तिः सृष्टि प्रलय साक्षिणी सुषुप्ति साक्षिणी सा एव जागृतादिदशा साक्षिणी सा एव सृष्टि साक्षिणी अपि भवति। अतएव तस्य क्रमः अत्र उच्यते। सृष्टेः प्रलयक्रमः उपदिष्ट इति सूचयन् मातरं नौ स्तौति। दृष्टिरूपमिदमं भावितं दृष्टिरूपमिदमं भावितं स्थेमरूपकरणांशुभिर्जगत् स्थेमरूपकरणांशुभिर्जगत् स्यादनाख्यमनिकेतयुक्तितः स्यादनाख्यमनिकेतयुक्तितः तत्पुनर्लयमनेन चात्मना तत्पुनर्लयमनेन चात्मना
यत् किमपि यं त्वया भावितं भवोऽयं भावना मात्रं न किञ्चित् परमार्थतः। तो तत्र यस्य कस्यापि हालिकस्य जाङ्गलिकस्य भावनया एव सृष्टिः न प्रणीयते। आप्तस्य यः परमेश्वरभावं प्राप्तः परमेश्वर्याः यद् भाव्यते तत्र भवनक्रियायाः अप्रतिहतत्वात् भवति दृष्टिः। तत् यत्किमपि भाव्यते तत् सृष्टिरूपेण परिणमति। यद् भाव्यते तत् दृष्टिरूपम् और तत्र तद् दृष्टिरेव सृष्टिः। स्थेमरूपकरणांशुभिर्यस्थेमः भवति स्थिरं स्थायिरूपेण करणांशुभिः करणविमर्शरश्मिभिः जगतः कल्पनं भवति। जगत् निर्मीयते आविर्भवति स्यादनाख्यमनिकेतयुक्तितः। तत्र अनाख्य और भाषाक्रमे सृष्टिस्थितिलय तो पुरापि प्रोक्तं क्रमः भवति सृष्टिस्थितिलय पर्यन्तम्। ततः उपरि अनाख्ये क्रमः न भवति। तत्र अक्रमः भवति। तो अनाख्यम अनिकेतयुक्तितः। अनिकेतः आधारादि राहित्यम आधार सर्वाधारत्वात् इतर आधार इतर वर्ज्यम भवति अनिकेतम। अनिकेतयुक्ति तत् पुनर्लयमनेन चात्मना। तदनन्तरम आत्मना यद्वा आत्मनि अनेन लयः भवति और ततः एव अनाख्ये धामनि यत्किमपि भाव्यते तत् सृष्टिरूपेण परिणमति। तत्र दृक्शक्तिरेव दृष्टि। दृक्शक्त्या यत्किमपि भाव्यते तत्सर्वं सृज्यते। तस्यैव नाम सृष्टिः। तो ईश्वर सृष्टिः भवति षट्त्रिंशत् तत्त्वात्मिका पंचभूतात्मिका पंचकलात्मिका और भुवनात्मिका वा। तो अत्र वागेवास्याः कारणं विश्ववृत्ते इति न्याय प्रतीकभूते स्थेमस्थायिनिरु तदुपेक्षित विषय वस्तु गृह्यते। ज्ञानादृतेनाथ सत्ता केनचिद् विषयीकृता ज्ञान रूपम ततो जगत् सर्वं ज्ञप्तिमात्रं वर्तते। यत् ज्ञप्तिपात्रं नास्ति यत् ज्ञानं यत् विमर्शात्मकं यत् नास्ति तस्य तत्तु अवस्तुभूतम्। अस्य विचारः श्वः भविष्यति। ओम नमो हम परार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततम पंचकृत्य विदायिने चिदानंद घनस्वामी। एकवारं लॉगआउट क्रियते सर्वेभ्यः लॉगआउट कृतं किम् यस्माभिः बहिर् सर्वे बहिर्गन् यत्र ऑफ कथं न जानीमः। भवतु खेदः जपने भी होता तमसि वृत्तिरेव